नाडे जङ्गेऽस्ति कुशलम् राक्षसानां महात्मनां विभीषणोऽपि ते भ्राता सुखे तिष्ठति सर्वदा एवमुक्त्वा च मुनिना स कृष्णवदनाभवत् विस्मितो देवराजोऽपि छलितो दुष्टयान नारदोऽपि गतः स्नातुं कैलासे मानसंसरः इन्द्रस्तां हन्तु कामोऽपि आगच्छ मन्दराचलम् यत्राश्रमोऽस्ति वै नूनं तृणबिन्दुर्महात्मनः क्षणं विश्रम्य तत्रैव धृत्वा केशेषु राक्षसीं हन्तुमिच्छसि देवेशो नाडी जिह्वां निशाचरीं तावत् तत्र समायातस्तृणबिन्दो निजाश्रमात् धृता क्रन्दति सा राजन्निन्द्रेणापि निशाचरी मां रक्षति पुण्यात्मा हन्यमाना च साम्प्रतम् तदा गत्य मुनिश्रेष्ठा तृणबिन्दुर्महातपाः जगादपुरतः स्थित्वा मुञ्चे मां महिलां वने जलपत्येवं मुनौ तस्मिन् महेन्द्रेण निशाचरी वज्रेण निहता भूया कोपयुक्तेन चेतसा स च कोप मुनिश्रेष्ठा प्रेक्षमाणो मुहुर्मुहुः यदेषा युवती दुष्टा निहता मे तपोवने ततस्त्वं मम शापेन निश्चया श्री भविष्यति इन्द्र उवाच एषा नाथ महादुष्टा राक्षसी निहता मया अहं स्वामी सुराणां च शापं मा देहि मेधुना मुनिरुवाच नूनं तपोवनेऽस्माकं दुष्टास्तिष्ठन्ति साधवः ममात्र तपसो भावा न निघ्नन्ति परस्परम् इत्युक्तो हि तदा चन्द्र प्राप्त स्त्रीत्वं न संशयः जगाम त्रिदिवं भूप हतशक्ति पराक्रमः नास्ति नो हि भवत्येव सर्वदा देव संसदे देवा दुःखं समापन्ना दृष्ट्वा स्त्रीत्वं गता हरिम् ततो देवगण सर्वे वासवेन समन्विताः जगमुश्च ब्रह्मसदनं तथा दीना शचेतदा ब्रह्मा भग्न समाधिश्च तावत् तत्रैव संस्थिताः देवा ऊचुश्च ते सर्वे वासवेन समन्विताः तृणबिन्दुर्मुने शापाद्यातस्त्रीत्वं सुराधिपः स मुने कोपवान् ब्रह्मन्नेव गच्छन्त्यनुग्रहम् पितामह उवाच न मनुरे पराधस्य तृणबिन्दोर्महात्मनः स्वकर्मणोपयातोऽसौ स्त्रीत्वं श्रीवदकारणात् चकार दुर्नयं देव देवराजोऽपि दुर्मदः जहार चित्रसेनां च सुगुप्तां धनदङ्गनाम् तथा जगान युवतीं तृणबिन्दोस्तपोवने तेन कर्म विपाकेन स्त्रीभावं वासवो गतः देवा ऊचुः यदसौ कृतवान् शम्भोर्दुनयन्ता दुरामतिः तत्सर्वं साधयिष्यामो वयं सच्चा समन्विताः कान्ता धनादिनाथस्य गूढा तिष्ठति या विभो तां च तस्मै प्रदास्यामः सर्वे कृतां तुप्तारां मतिम् त्रयोदश्यां चतुर्दश्यां देवराजा शचेयुतः नन्दने चार्चना कर्ता सर्वदा यक्षरक्षसाम् तथा सचेतदा गूढं चित्रसेना मृगय्य च ममोच यक्षभवनं प्रियकष्टानुवर्तिनीम् एतस्मिन्नन्तरे दूतो काले लङ्कां समागतः धनेशं कथयामास चित्रसेना समागमं सच्चा शाकं समायाता तव कान्ता धनाधिपः सखीं स्वामतुलां प्राप्य चरितार्था बभूवसा धनेशोऽपि कटार्थो भुज्जगाम निजविश्मनि देवा ऊचुः सर्वमेतत्कृतं ब्रह्मन् प्रसादात्तेन संशयः पतिहीना यथा नारे नातिहीनं यथा बलं गोकुलं कृष्णहीनं तु तथेन्द्रेण वरावते जपक्रिया तपोदानं ज्ञानं तीर्थं च वै प्रभो वासवस्य समाख्याहे यत्तस्त्रीत्वाद् विमुच्यते ब्रह्मोवाच निहन्तुं न मुने शापं समर्थोऽहं न शङ्करः तीर्थ चान्यत्र पश्यामि मुक्त्वैवं विष्णुपूजनम् अष्टाक्षरेण मन्त्रेण पूजनं च तथा जपं करोतु विधिवश्चक्र स्थित्वाद्येन मुच्यते एकाग्र मनसा शक्र स्नात्वा श्रद्धा समन्वितः ॐ नमो नारायणायेति जपत्वात्मात्मशुद्धये लक्षद्वये कृते जाप्य स्त्रीभावान् मुच्यसे हरे इति श्रुत्वा तथाकर्षित् ब्रह्मोक्तं वचनं हरिः स्त्रीभावाच्च विनिर्मुक्तस्तदा विष्णुप्रसादतः मार्कण्डेय उवाच इति ते कथितं सर्वं विष्णुमाहात्म्यमुत्तमं मया भृगुनियुक्तेन कुरु सर्वं मतन्द्रितः शृण्वन्ति ये विष्णुकथां कल्मषा वीर्यं हि विष्णोऽखिलकारणस्य ते मुक्तपापः परदारगामिनो विशन्ति विष्णो परमं पदं ध्रुवम् सूत उवाच इति सम्बोधितस्तेन मार्कण्डेयेन पार्थिवः नरसिंहं समाराध्य प्राप्तवान् वैष्णवं पदम् एतत्ते कथितं सर्वं भरद्वाजा मुने मया सहस्रानेकचरितं किमन्यत् कथयामि ते कथामिमां यस्तु शृणोति मानव पुरातनीं सर्वमुक्तिदं च या सम्प्राप्य सज्ञानमतेव निर्मलं तेनैव विष्णुं प्रतिपद्यते जनः इति श्रीनरसिंहपुराणे सहस्रानेकचरिते अष्टाक्षरमन्त्रकथनं नाम 63तमोऽध्यायः। अतः 64तमोऽध्यायः भगवत भजन की श्रेष्ठता और भक्त पुंडरीक का उपाख्यान।
श्रीभरद्वाज उवाच सत्यं केचित् प्रशंसन्ते तपशौचं तथा परे सांख्यं केचित् प्रशंसन्ते योगमन्ये प्रचक्षते ज्ञानं केचित् प्रशंसन्ते समलोष्टास्मकाञ्चनाः क्षमां केचित् प्रशंसन्ते तथैव च दयार्जवम् केचित् दानं प्रशंसन्ते केचित् दाहो परं शुभं सम्यक् ज्ञानं परं केचित् वैराग्यमुत्तमम् अग्निष्टोमादिकर्माणि तथा केचित् परं विदुः आत्मध्यानपरं केचित् सांख्यतत्त्वार्थवेदिनः धर्मार्थकाममोक्षाणां चतुर्णामिह केवलम् उपायापदभेदेन बहुदैवं प्रचक्षते एवं चावस्थते लोके कृताकृत्या विधौ नराः यो मेऽहमेव गच्छन्ते विमुक्ता पापकर्मभिः यदेतेषु परं कृत्या मनुष्ठेयं महात्मभिः वक्तुमर्हसि सर्वज्ञा मम सर्वार्थसाधनम् सूत उवाच श्रूयतामिदमत्यन्तं गूढं संसारमोचनम् अत्रे बोधाहरन्ते मामितिहासं पुरातनम् पुण्डरीकस्य संवादं देवर्षेनारदस्य च ब्राह्मणसुतसम्पन्ना पुण्डरीको महामतिः आश्रमे प्रथमे तिष्ठन् गुरुणां वशगास्तदा जितेन्द्रियो जितक्रोधो सन्ध्योपासनधिष्ठितः वेदवान्दकनिपुणः शास्त्रेषु च विचक्षणः तमेद्भिः साधु यत्नेन सायं प्रातर्हुताशनः ध्यात्वा यज्ञपतिं विष्णुं सम्यगाराधयन् विभुं तपः स्वाध्याये निरता साक्षात् ब्रह्मसुतो यथा उदकेन्दन पुष्पार्थे रसकृतर्पयन् गुरुन् माता पितृभ्यं शुश्रो भिक्षाहारे जनप्रियः ब्रह्मविद्यामधीयान प्राणायामपरायणः तस्य सर्वार्थभूतस्य संसारेत्यन्तनिस्पृहा बुद्धिरासिन महाराजा संसाराण्णवतारिणे पितरं मातरं चैव भ्रातॄन् पितामहान् पितृभ्यान् मातुलांश्चैव सखीन् सम्बन्धिबान्धवान् परित्यज्य मोहोदारस्त्रीणीवानि विधास्मुकम् विचचार महीमेतां शाकमूलफलाशनः अनित्यं यौवनं रूपं मायुषं द्रव्यसञ्चयम् इति सञ्चित्तयानेन त्रैलोक्यं लोष्टवत् स्मृतं पुराणोदितमार्गेण सर्वतीर्थानि वै मुने गमिष्यामि यथा कालमिति निश्चितमानसम् गंगां च यमुनां चैव गोमतीर्थ च गाण्डवीं शतद्रौ चापयोष्टिं च सरयुं च सरस्वतीं प्रयागं नर्मदां चैव महानद्यो नदामपि गयां च विन्ध्यतीर्थानि हिमवत्प्रभुवाणि च अन्यानि च महातेजस्तीर्थानि च महाव्रतः स चाचार महाबाहुर्यथा कालं यथा विधिः कदाचित् प्राप्तवान् वीरशालग्रामं तपोधनः पुण्डरीको महाभाग पुण्यकर्मवशानुगः आसेव्यमानमशिवे तत्त्वविद्भिर्तपोधने मुनीनाश्रमं रम्यं पुराणेषु च विश्रुतम् भूषितं चक्रनद्या च चक्राङ्कितशिलातलं रम्यं विविक्तं विस्तीर्णं सदा चित्तप्रसादकं केचित् चक्राङ्कितास्तस्मिन् प्राणिनस्पुण्यदर्शना विचरन्ते यथा कामं पुण्यतीर्थप्रसङ्गिनः तस्मिन् क्षेत्रे महापुण्ये शालग्रामे महामतिः पुण्डरीका प्रसन्नात्मा तीर्थानि समसेवता स्नात्वा देवहृदे तीर्थे सरस्वत्यां च सुव्रतः जातिस्मर्यां चक्रतुण्डे चक्रनद्यामृतेस्त्वपि तथान्यान्यपि तीर्थानि तस्मिन्नेव चचारसः तथा क्षेत्रप्रभावेण तीर्थानां चैव तेजसा मनप्रसादमगमत्तस्य तस्मिन् महात्मनः सोऽपि तीर्थे विशुद्धात्मा ध्यानयोगपरायणः तत्रैव सिद्धिमाकाङ्क्षन् समाराध्य जगत्पतिं शास्त्रोक्तेन विधानेन भक्त्या परमया युतः उवास चिरमेकाकी निर्द्वन्द्वसयतेन्द्रियः शाकमूलफलाहार सन्तुष्टः समदर्शनः यमश्च नियमश्चैव तथा चासनबन्धने प्राणायामे सुतीक्ष्णे च प्रत्याहारश्च सन्तते धारणाभिस्तथा ध्याने समाधिभिरतन्द्रितः योगाभ्यासन्तदा सम्यक् चित्रे विगतकल्मषः आराध्य देवदेवेशं तद्गतेनान्तरात्मना पुण्डरीको महाभाग पुरुषार्थ विशारदः प्रसादं परमाकाङ्क्षन् विष्णु तद्गतमानसः तस्य तस्मिन् निवसता शालग्रामे महात्मनः पुण्डरीकस्य राजेन्द्र कालो गच्छन्महत्ततः मुने कदाचितं देशं नारद परमार्थवित् जगाम सुमहातेजा साक्षादाध्यात्मनिभः तं द्रष्टुकामदेवर्षे पुण्डरीकं तपोनिधिं विष्णुभक्ते परितात्मा वैष्णवानां हिते रतः स दृष्ट्वा नारदं प्राप्तं सर्वतेजप्रभान्वितं महामतिं महाप्राज्ञं सर्वागमविशारदं प्राञ्जले प्रणतो भूत्वा पृष्ठहृष्टेन्तरात्मना अर्घ्यं दत्त्वा यथा योग्यं प्राणामकरोत्ततः कोऽयमत्यद्भुतकार तेजस्वी हृष्टवेषदृक् अतोऽद्य हस्तसुमुखो जटामण्डलभूषणः विवस्वानथ वा वान्ये वृन्दोवरुण एव वा इति सञ्चितयन् विप्र प्रपच्छ परमद्युतिः पुण्डरीक उवाच को भवानी सम्प्राप्त कुतो वा परमद्युते त्वद्दर्शनं य पुण्यानां प्रायेण भुवि दर्शनं नारद उवाच
नारदोह मनुप्राप्तस्त्वद्दर्शन कुतूहलात् पुण्डरीक हरिर्भक्तस्त्वादृशासृतं द्विजः स्मृता सम्भाषितो वापि पूजितो वा द्विजोत्तमः पुनः ते भगवद्भक्तश्चाण्डालोऽपि दच्छया दासोऽहं वासुदेवस्य देवदेवस्य साङ्गिणः इत्युक्तोद्यार्देनासो भक्तिपर्याकुलात्मना प्रोवाच मधुरं विप्रस्तद्दर्शन सुविस्मितः पुण्डरीक उवाच धन्योऽहं देहिनां मद्या सुपूज्योऽहं सुरैरपि कृतार्थः पितरो मेद्या सम्प्राप्तं जन्मनः फलम् अनुगृहीष्व देवस्ते त्वद्भक्तस्य विशेषतः किं किं करोम्यहं विद्वान् भ्राम्यमाणं स्वकर्मभिः कर्तव्यं परमं गुह्यमुपदेष्टुं समर्हसि त्वं गते सर्वलोकानां वैष्णवानां विशेषतः नारद उवाच अनेकानि शास्त्राणि कर्माणि च तथा द्विजा धर्ममार्गाश्च बहवस्तथैव प्राणिनः स्मृताः वैलक्षण्यं च जगतस्तस्मादेव द्विजोत्तमः अव्यक्ता जायते सर्वस्सर्वात्मकं जगत् इत्येवं प्राहुरपरे तत्रैव लयमेव च आत्मानो बहवः प्रोक्ता नित्या सर्वागतस्तथा अन्यैर्मतिर्मला श्रेष्ठा त्वत्त्वा लोकान् तत्परे एवमामद्य सञ्चित्य यथामति यथा श्रुतं वदन्ति रसिया सर्वे नानामतविशारदाः शृण्वस्वावहितो ब्रह्मन् कथयामि तवानघ परमार्थमिदं गुह्यं घोरसंसारमोचनम् अनागतमतीतं च विप्रकृष्टमते वयत् न गृह्णाते नृणां दृष्टिर्वर्तमानाश्च संस्थिता शृण्वस्वावहितं तात कथयामि तवानघ यत्प्रोक्तं ब्रह्मणा पूर्वं पृच्छामो मम सुव्रतः कदाचित् ब्रह्मलोकस्य पद्मयोनिं पितामहं प्रणिपत्य यथा न्यायं पृष्टवान् हव्ययम् नारद उवाच किं तज्ज्ञानं परं देव कस्य योगा परस्तथा एतन्मेतत्कुतः सर्वं तमाचक्ष्व पितामह ब्रह्मोवाच या परा प्रकृते प्रोक्ता पुरुषा पञ्चविंशकः स एव सर्वभूतानां नर इत्यभिधीयते नराज्जातानि तत्त्वानि नराणीति ततो विदुः तान्येव चायनं तस्य तेन नारायण स्मृतः नारायण जगत्सर्वं सर्गकाले प्रजायते तस्मिन्नेव पुनस्तच्च प्रलये सम्प्रलीयते नारायण परं ब्रह्म तत्त्वं नारायण परं ज्योतिरात्मा नारायण परः परादपि परश्चासो तस्मान्नाते परं मुने यच्च किञ्चित् जगत्यस्मिन् दृश्यते श्रूयते पिबा अन्तर्बहिश्च तत्सर्वं व्याप्यं नारायण स्थितः एवं विदित्वा तं देवा साकारं व्याहरन् मुहुः नमो नारायणायेति ध्यात्वा चान्यन्मानसा किं तस्य दान किं तीर्थे किं तपोभे किमध्वरे यो नित्यं ध्यायते देवं नारायणमनन्यधे एतज्ज्ञानं वरं नाथ योगश्चैव परस्तथा परस्परविरुद्धार्थे किमन्ये शास्त्रविस्तरे बहवोऽपि यथा मार्गा विशन्ते महत्पुरं तथा ज्ञानानि सर्वाणि प्रविशन्ते तमीश्वरं स सर्वगतो देवा सूक्ष्मो व्यक्ता सनातनः जगदादिरनदाद्यन्ता स्वयं भूर्भूर्तभावनः विष्णुर्विभुरचिन्त्यात्मा नित्य सदसदात्मकः वासुदेवो जगद्वासा पुराण कविरव्ययः यस्मात् प्राप्तस्तिं कृष्णं त्रैलोक्यं सचराचरं तस्मात् स भगवानिन्दो विष्णुरित्यभिधीयते यस्माद्वा सर्वभूतानां त्वाद्यतानां युगाक्षैः तस्मिन् निवास संसर्गे वासुदेवस्तस्तु सः तमाहो पुरुषं केचिदीश्वरमव्ययम् ज्ञानमात्र केचिच्च केचित् ब्रह्म परं तथा केचित् कालमनाद्यन्तं केचित् जीवं सनातनं केचिच्च परमात्मानं केचिच्चैव मनामयं केचित् क्षेत्रज्ञमित्याहो केचित् षड्विंशकः तथा अङ्गुष्ठमात्रं केचिच्च केचित् पद्मरजोपमम् एते चान्ये च मुनिभिः संज्ञाभेदा पृथग्विदाः शास्त्रेषु कथा विष्णुर्लोकाभ्यो महाकारका एकं यदि भवेच्छास्त्रं ज्ञाननिस्संशयं भवेत् बहुत्वादिह शास्त्राणां ज्ञानतत्त्वं सुदुर्लभम् आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायण सदा त्यक्त्वा व्यामोहकान् सर्वान् तस्मात् छात्रविस्तरान् अनन्यचेता ध्यायस्व नारायणमतन्द्रितः एवं ज्ञात्वा सततं देवदेवं तमव्ययं क्षिप्रं यास्यसि तत्रैव सायुज्यं नात्र संशयः स्वत्वेदं ब्रह्मणा प्रोक्तं ज्ञानयोग्यं सुदुर्लभं ततोऽहमासं विप्रेन्दन् नारायणपरायणः नमो नारायणायेते विदुर्ब्रह्म शाश्वतम् अन्तकाले जपंसस्ते यान्ति विष्णो परं पदम् तस्मान्नारायणस्तात परमात्मा सनातनः अनन्या मनसा नित्यं ध्येयस्त्वत्त्वविचिन्तके नारायणो जगद्व्यापे परमात्मा सनातनः जगतां सृष्टिसंहार परिपालन तत्परः श्रवणापठनाच्चैव निदिध्यासन तत्परे आराध्य सर्वथा ब्रह्मन् पुरुषेण हितेशिणा निःस्पृहा नित्यसन्तुष्टा ज्ञानिना संयतेन्द्रिया निर्ममा निरहङ्कारा रागद्वेषा विवर्जिताः अपेक्षा पतिता शान्ता सर्वसङ्कल्पवर्जिताः ध्यानयोगा परा ब्रह्मन् ते पश्यन्ति जगत्पतिं त्यक्त्वा
एतत्त्रया महात्मानो वासुदेवं हरिं गुरुं कीर्तयन्ते जगन्नाथं ते पश्यन्ति जगत्पतिं तस्मात् तत्त्वमपि विप्रेन्दा नारायण परो भव तदन्याको महोदारा प्रार्थितं दातुमीश्वरः हेलया कीर्तितो यो वै स्वं पदं दिशन्ति द्विजा अपि कार्यस्तु या चैव जपस्वाध्याय एव च तमेवोद्दिश्य देवेशं कुरु नित्यमतन्द्रतः किं तत्र बहुभिर्मन्त्रे किं तत्र बहुभिर्वृते नमो नारायणायेति मन्त्र सर्वार्थसाधकः चीरवासा जटाधारे त्रिदण्डे मुण्ड एव च भूषितो वा द्विजश्रेष्ठानलिङ्गं धर्मकारणं योनिसंसा दुरात्मानं पापाचाररता सदा तेऽपि यान्ते परं स्थानं नरा नारायणाश्रया जन्मान्तरसहस्रेषु यश सद्बुद्धिर्दृशि दासोऽहं वासुदेवस्य देवदेवस्य साङ्गिणः प्रयाते विष्णुसालोक्यं पुरुषो नात्र संशयः किं पुनस्तद्गतप्राण पुरुषाश्रयतेन्द्रियः सूत उवाच इत्युक्त्वा देवदेवर्षे तत्रैवान्तर्धीयत परोपकारनिरतस्त्रैलोक्यस्तेकभूषणः पुण्डरीकोऽपि धर्मात्मा नारायणपरायणः नमस्तु केशवायेते पुनः पुनरुदीरयन् प्रसीदस्त्व महायोगे निद्यमुच्चार्य सर्वदा हृत्पुण्डरीके गोविन्दं प्रतिष्ठाप्य जनार्दनं तपःसिद्धिकरेरण्ये शालग्रामे तपोधनः उवासाचिरमेकाकी पुरुषार्थः विचक्षणः स्वप्नेऽपि केशवादन्यन् न पश्यति महातपाः निन्द्रापि तस्य नैवासेत् पुरुषार्थाभिरोधिने तपसा ब्रह्मचर्येण शौचेन च विशेषतः जन्म जन्मान्तरारूढ संस्कारेण च सद्विजः प्रसादादेव देवस्य सर्वलोकैकसाक्षिणः अवाप परमां सिद्धिं वैष्णवीं वीतकल्मषः सिंहव्याघ्रस्तधान्योऽपि मृगा प्राणी विहिंसका विरोधं सहजं हित्वा समेतास्तस्य सन्निधौ निवसन्ते द्विजश्रेष्ठा प्रशान्तेन्द्रियभृतयः तथा कदाचित् भगवान् पुण्डरीकस्य धीमतः प्रादुरासे जगन्नाथ पुण्डरीकाय तीक्ष्णः शङ्खचक्रगदापाणि पीतवासा सृजुक्कुलः श्रीवत्सवक्षा श्रीवासा कौस्तुभेन विभूषितः आरोग्य गरुडं श्रीमान् नञ्जनाचलसन्निभः मेरुशृङ्गमिवारूढ कालमेघस्तडिद्युतिः राजतेनाथपत्रेण मुक्तादाम विलम्बिना विराजमानो देवेश चामरव्यजनाद्दिवे तं दृष्ट्वा देवदेवेशं पुण्डरीकाकृताञ्जलिः पपात शिरसा भूमौ साधुसावनतो द्विजः पिबन्निवर्षिकेशं नयनाभ्यां समाकुलः जगाम महतीं तृप्तिं पुण्डरीकस्थगानगः तमेवालोकयन् वीरश्चिरप्रार्थितदर्शनः ततस्तमाह भगवान् पद्मनाभस्त्रिविक्रमः प्रेतोऽस्मि वत्सभद्रं ते पुण्डरीकमहामते वर्णं रे सुदास्यामि यत्ते मनसि वर्तते सूत उवाच एतत् श्रुत्वा तु वचनं देवदेवेन भाषितम् इदं विज्ञापयामास पुण्डरीको महामतिः पुण्डरीक उवाच क्वाहमत्यन्त दुर्बुद्धे क्व चात्मा हितवीक्षणम् यद्दिदं मम देवेशात् तदाज्ञापाय माधवः एवमुक्तोऽथ भगवान् सुप्रीता पुनरब्रवीत् पुण्डरीकं महाभागं तदाञ्जलिमुपस्थितम् श्रीभगवानुवाच आगच्छ कुशलं तेस्तु मयैव सा सुव्रतः मद्रोपधारि नित्यात्मा ममैव पार्षदो भव सूत उवाच एवमुक्तमुते प्रीत्या श्रीधरे भक्तवत्सले देवदुन्दोभयोनेदो पुष्पवृष्टिपिपात च देवास्त्रेन्द्रस्ता सिद्धा साधु साध्वित्यथा ब्रुवन् जगोश्चास्त्यगन्धर्वा किन्नराश्च विशेषतः अथैनं समुपादाय वासुदेवो जगत्पतिः जगाम गरुडारूढ सर्वदेव नमस्कृतः तस्मात् त्वमपि विप्रेन्द्र विष्णुर्भक्ते समन्वितः तच्चेत् तद्गत प्राणास्तात् भक्तानां हिते रतः अर्चयित्वा यथा योग्यं भजस्व पुरुषोत्तमं शृणु तत्कथा पुण्या सर्वपाप प्रणाशिनी येनोपायेन विप्रेन्द विष्णु सर्वेश्वरेश्वरः प्रीतो भवति विश्वात्मा तत्कुरुस्व सुविस्तरम् अश्वमेध सहस्रेण वाजपेयशतैरपि नाप्नुवन्ते गतिं पुण्यां नारायण पराङ्मुखाः अजरमरमेकं ध्येयमाद्यन्तशून्यं सगुणविगुणमाद्यं स्थूलमत्यन्तसूक्ष्मं निरुपममुपयेयं योगिनां ज्ञानगम्यं त्रिभुवनगुरुमीशं त्वां प्रपन्नोऽस्मि विष्णो इति श्रीनरसिंहपुराणे पुण्डरीकनारदसंवादे 64तमोऽध्यायः। अथ 65तमोऽध्यायः। भगवत संबंधी तीर्थ और उन तीर्थों से संबंध रखने वाले भगवान के नाम। तद्वाज उवाच तत्तो हे श्रोतुमिच्छामि गुह्य क्षेत्राणि वे हरे नामानि च सुगुह्यानि वदपापहराणि च। सूत उवाच मन्दरस्थं हरिं देवं ब्रह्मा पृच्छति केशवं भगवन्तं देवदेवं शङ्खचक्र गदाधरं ब्रह्मोवाच केषु केषु च क्षेत्रेषु द्रष्टव्योऽसि मया हरे भक्तेरन्यसुरश्रेष्ठ मुक्तिकामिर्विशेषतः यानि ते गुह्यनामानि क्षेत्राणि च जगत्पते तान्यहं श्रोतुमिच्छामि त्वत्तः पद्मायते क्षणः किं जपन् सुगतिं याति नरो नित्यमतन्द्रितः त्वद्भक्त्यानां हितार्थाय तन्मे वद सुरेश्वरः। श्रीभगवानुवाच
शृणस्वावहितो ब्रह्मन् गुह्यानामानि मेदुना क्षेत्राणि चैव गुह्यानि तव वक्ष्यामि तत्त्वतः कोकामुखे तु वाराहं मन्दरे मधुसूदनम् अनन्तं कपिलद्वीपे प्रभासे रविनन्दनं माल्योदपानि वैकुण्ठं महेन्द्रे तु नृपात्मजं वृषभे तु महाविष्णुं द्वारकायां तु भूपतिं पाण्डवसय्ये तु देवेशं वसुरूढे जगत्पतिं वल्ले वटे महायोगं चित्रकूटे नराधिपं निमेषे तवासं च गवां निष्क्रमणे हरिं शालग्रामे त्रिपोवासमचिन्त्यं गन्धमादने कुब्जागारे ऋषिकेशं गन्धद्वारे पयोधरं गरुडध्वजं तु सकले गोविन्दं नाम सायके वृन्दावने तु गोपालं मथुरायां स्वयंभुवं केदारे माधवं विन्द्याद्वाराणस्या तु केशवं पुष्करे पुष्कराक्षं तु दृष्टदुम्ने जयध्वजं तृणाबिन्दुवने वीरम् अशोकं सिन्धुसागरे कसेरटे महाबाहुं ममृतं तेजसे वने विश्वासयोपे विश्वेशं नरसिंहं महावने हलङ्गरे रिपुहरं देवाशालां त्रिविक्रमं पुरुषोत्तमं दशपुरे कुब्जने वामनविदुः विद्याधरं वितस्तायां वराहे धरणीधरं देवदारुवने गुह्यं कावेर्यं नगशायिनं प्रयागे योगमूर्तिं च पयोष्णां च सुदर्शनं कुमारतीर्थे कौमारं लोहिते हयशीर्षकम् उज्जयिन्यां त्रिविक्रमं लिङ्गकूटे चतुर्भुजं हरिहरं तु भद्रायां दृष्ट्वा पापात्मनमुच्यते विश्वरूपं कुरुक्षेत्रे मणिकुण्डे हलायुधं लोकनाथमयोध्यां कुण्डिने कुण्डिनेश्वरं भण्डारे वासुदेवं तु चक्रतीर्थे सुदर्शनम् आड्ये विष्णुपदं विद्या छूकरे शूकरं विदुः ब्रह्मे सम्मानसे तीर्थे दण्डके श्यामलं विदुः त्रिकोटे नागमोक्षं च मेरुपृष्ठे च भास्करं विरजं पुष्पभद्रायां बालं केरले विदुः यस्करं विपाशायां महिष्मत्यां हुताशनं क्षीराब्दो पद्मनाभं तु विमले तु सनातनं शिवनद्यां शिवकरं गयायां च गदाधरम् सर्वत्र परमात्मानं य पश्यति समुच्यते अष्टषष्टिश्च नामानि कथितानि मया तव क्षेत्राणि चैव गुह्यानि कथितानि विशेषतः एतानि मम नामानि रहस्यानि प्रजापते या पठे प्रातरुत्थाय शृणुयाद्वापि नित्यशः गवां शतसहस्रस्य दत्तस्य फलमाप्नुयात् दिने दिने स्थिरभूत्वा नामान्येतानि या पठेत् द्विस्वप्नं न भवेत् तस्य मत्प्रसादान्न संशयः अष्टषष्टिस्तु नामानि त्रिकालं या पठेन्नरः विमुक्तः सर्वपापेभ्यो मम लोके समोदते द्रष्टव्यानि यथा शक्त्या क्षेत्राण्येत्यानि मानवे वैष्णवेस्तु विशेषेण तेषां मुक्ति ददाम्यहम् सूत उवाच हरिं समभ्यर्चत दग्निसंस्थितो हरिं स्मरन् विष्णुदिने विशेषतः इमं स्तवं यः पठते स मानव प्राप्नोति विष्णोरमृतात्मकं पदम् इति श्रीनरसिंहपुराणे आद्ये धर्मार्थमोक्षदायिने विष्णुवल्लभे पंचषष्टितमोऽध्यायः अथ षड्षष्टितमोऽध्यायः अनन्यानि तीर्थों तथा सह्याद्रि और आमलक ग्राम के तीर्थों का माहात्म्य। सूत उवाच उक्त पुण्यस्तवो ब्रह्मन् हरेरेभिश्च नामभि पुनरन्यानि नामानि ज्ञानितानि निबोध मे गंगा तु प्रथमं पुण्यां यमुना गोमते पुनः सरयो सरस्वती च चन्द्रभागा चर्मण्वते कुरुक्षेत्रं गया चैव पुष्कराणि तथार्बुदं नर्मदा च महापुण्या तीर्थान्येत्यानि चोत्तरे तापे पयोष्णे पुण्ये द्वे तत्संगातीर्थमुत्तमं तथा ब्रह्मगिरिश्चापि मेघलाभि समन्विताः विरजं च तथा तीर्थं सर्वपापक्षयङ्करं गोदावरी महापुण्यां सर्वत्र चतुरानना तुङ्गभद्रा महापुण्यां यत्राहं कमलोद्भव हरेण सार्धं प्रीत्या तो वसामि मुनिपूजितः दक्षिणगङ्गा कृष्णा तो कावेरी च विशेषतः सय्ये त्वामलकग्रामे स्थितोऽहं कमलोद्भव देवदेवस्य नाम्ना तो तुया ब्रह्मन् सदार्चितः तत्र तीर्थान्यनेकानि सर्वा पापहराणि वे येषु स्नात्वा च पीत्वा च पापान्मुच्यति मानवः। सूत उवाच इत्येवं कथयित्वा तो तीर्थयानि मधुसूदनः ब्रह्मणे गतवान् ब्रह्मन् ब्रह्मापि स्वपुरं गतः। भरद्वाज उवाच तस्मिन्नामलकग्रामे पुण्यतीर्थानि यानि वै तानि मे वद धर्मज्ञा विस्तरेण यथार्थतः क्षेत्रोत्पत्तिं च माहात्म्यं यत्रा पर्वं च यत्र तत् तत्रासो देवदेवेशा पूज्यते ब्रह्मणा स्वयं। सूत उवाच शृणु विप्र प्रवक्ष्यामि पुण्यं पापप्रणाशनं सय्यामलकतीर्थस्य उत्पत्त्यादि महामुने पुरा सय्यवनोद्देशे तरुर्रामलको महान् आसीत् ब्रह्मन् महोग्रोऽयं नाम्नायं चोच्यते बुधे फलानि तस्य वृक्षस्य महन्ते सुरसानि च दर्शनीयानि दिव्यानि दुर्लभानि महामुने परेषां ब्राह्मणानां तो परेण ब्रह्मणा पुरा सादृष्टस्तु महावृक्षो महाफलसमन्वितः किमेतदिति विप्रेन्द्र ध्यानदृष्टिः परो भवत् ध्यानेन दृष्टमस्तत्र पुनरामलकं तरुं तस्योपरि तु देवेशं शङ्खचक्रगदाधरम् उत्थाय च पुनः पश्यत् प्रतिमामेव केवलां तत्पादं भूतले देव प्रविवेश महातरुः
ततस्त्वाराधयामासा देवदेवेशमव्ययम् गन्धपुष्पादिभिर्नित्यम् ब्रह्मा लोकपितामहः 12 सप्तभिस्तो संख्याभे पूजितो हरिः तस्मिन् क्षेत्रे मुनिश्रेष्ठा माहात्म्यम् तस्य को वदेत् श्रीसय्यामलकग्रामे देवदेवेशमव्ययम् आराध्यतीर्थे सम्प्राप्ता 12 प्रतिचतुर्मुखम् तस्य पादतले तीर्थम् निःसृतम् पश्चिमामुखम् तच्चक्रतीर्थमभवत् पुण्यम् पाप प्रणाशनम् चक्रतीर्थेन रस्नात्वा सर्वपापे प्रमुच्यते बहुवर्षसहस्राणि ब्रह्मलोके महीयते शङ्खतीर्थेन रस्नात्वा वाजपेयं फलं लभेत् पौषे मासे पुष्यार्के तत्राद्या दिवसं मुने ब्रह्मणा कुण्डिका पूर्वं गंगा तोय प्रपूरिता तस्या द्रौपदा ब्रह्मस्तत्र तीर्थे शुभं हरेत् नाना तत्कुण्डिका तीर्थं शिलागृह समन्वितं तत्तीर्थे मनुजा स्नात्वा तदानीं सिद्धिमाप्नुयात् त्रिरात्रो योषितो भूत्वा यत्रस्तत्र स्नाति मानवः सर्वपापे विनिर्मुक्तो ब्रह्मलोके महीयते कुण्डिका तीर्थादुत्तरे पिण्डस्थानाच्च दक्षिणे ऋणमोचन तीर्थं हि तीर्थानां गुह्यमुत्तमम् त्रिरात्रमुचितो यस्तु तत्र स्नानं समाचरेत् ऋणे स्त्रीभिरसो ब्रह्मन् मुच्यते नात्र संशयः श्राद्धं कृत्वा पितृभ्यश्च पिण्डस्थाने श्रियो नरः पितॄनुद्दिश्य विधिवत् पिण्डान् निर्वापयिष्यते सुतृप्ता पितरो यान्ते पितृलोकं न संशयः पञ्चरात्रोषितस्नाहि तीर्थं वै पापमोचने सर्वपापक्षयं प्राप्य विष्णुलोके समूदते तत्रैव महतीं धारां शिरसा यस्तु धारयेत् सर्वकृतफलं प्राप्य नागपृष्ठे महीयते धनुपाते महातीर्थे भक्त्या स्नानमाचरेत् आयुर्भोगफलं प्राप्य सर्वलोके महीयते शरबिन्दो नरस्नात्वा शतक्रतो पुरं व्रजेत् वाराहतीर्थे विप्रेन्द सह्ये स्नानानमाचरेत् अहोरात्रिशितो भूत्वा विष्णुलोके महीयते आकाशगंगा नाम्ना च सह्याग्रे तीर्थमुत्तमम् शिलातलात्तो ब्रह्म निर्गता श्वेति मृत्तिका तस्यां भक्त्या तु यस्नाते नरद्विजवरोत्तमः सर्वकृतफलं प्राप्य विष्णुलोके महीयते ब्रह्मण्डम्बलं सह्याद्रे यद्यत्तोतोऽयमिनिर्गमः तत्र तीर्थं विजानेः स्नात्वा पापात् प्रमुच्यते सह्याद्रे गत्वा नित्यं स्नात्वा पापात् प्रमुच्यते एतेषु तीर्थेषु नरो द्विजेन्द्र पुण्येषु सह्याद्रि समुद्भवेषु दत्त्वासु पुष्पाणि हरिं च भक्त्या विहाय पापं प्रविवेश्य विष्णुम् सकलतीर्थातितो येषु गंगायां तो पुनः पुनः सर्वतीर्थमयी गंगा सर्वदेवमयो हरिः सर्वशास्त्रमयी गीता सर्वधर्मोदयापरः एवं ते कथं विप्राच्छित्रमाहात्म्यमुत्तमम् श्रीसय्यामलकग्रामे तीर्थे स्नात्वा फलानि च तीर्थानामपि यत्तीर्थं तत्तीर्थं द्विजसत्तम देवदेवस्य पादस्य तलाद्भुविनिसृतम् अम्बोयुगं तुरगमेत सहस्रतुल्यं तच्चक्रतीर्थमिति वेदविदो वदन्ति स्नानाच्च तत्र मनुजा न पुनर्भवन्ति पादो प्रणम्य शिरसा मधुसूदनस्य गंगा प्रयाग गमने मिष पुष्कराणि पुण्ययुतानि कुरुजाङ्गलयामुनानि कालेन तीर्थसलिलानि पुनन्ति पापं पादोतकं भगवतस्तु पुनाति सद्यः इति श्रीनरसिंहपुराणे तीर्थप्रशंसायां 66तमोऽध्यायः अथ 67तमोऽध्यायः मानसतीर्थ व्रत तथा नरसिंहपुराण का महात्म्य सूत उवाच तीर्थानि कथान्येवं भोवानि द्विजसत्तम मानसानि हि तीर्थानि फलदानि विशेषतः मनो निर्मलता तीर्थं रागादिभिर्नाकुल सत्यं तीर्थं दया तीर्थं तीर्थमिन्द्रिय निग्रहः गुरु शुश्रूषणं तीर्थं मातृशुश्रूषणं तथा स्वधर्माचरणं तीर्थं तीर्थमग्निरुपासनम् एतानि पुण्यतीर्थानि व्रतानि शृणु मेधुना एकभुक्तं तथा नक्तमुपवासं च वै मुने पूर्णमास्यामवावस्याम् एकभुक्तं समाचरेत् तत्रैकभुक्तं कुर्वाण पुण्यां गतिमवाप्नुयात् चतुर्थ्यां तु चतुर्दश्यां सप्तम्यां नक्तमाचरेत् अष्टम्यां तु त्रयोदश्यां सह प्राप्नोति विवञ्चितम् उपवासो मुनिश्रेष्ठ एकादश्यां विधीयते नरसिंहं समभ्यर्च्य सर्वपापे प्रमुच्यते हस्तयुक्तेर्कदिवसे सौरनक्तं समाचरेत् स्नात्वार्कमध्ये विष्णुं च ध्यात्वा रोगात् प्रमुच्यते आत्मानो द्विगुणाक्षायां यदा सन्तिष्ठते रवे सौरनक्तं विजानेयान् न नक्तं निशिभोजनं गुरुवारे त्रयोदश्याम् अपराह्णे जले ततः तर्पयित्वा पितृदेवान् ऋषिंश्चातिलतण्डुले नरसिंहं समभ्यर्च्य यः करोत्युपवासकम् सर्वपाप विनिर्मुक्तो विष्णुलोके महीयते यदा अगस्त्योदये प्राप्ते तदा सप्तसुरात्रिषु अर्घ्यं दद्यासमभ्यर्च्य अगस्त्याय महामुने संकेतोऽयं निक्षेप्य शतपुष्पाक्षतैर्युतं मन्त्रेणानेन वै दद्यात् शतपुष्पादिनार्चिते काशपुष्प प्रतीकाश अग्निमारुतसम्भव मित्रावरणयो पुत्र कुम्भयोने नमोऽस्तुते आतापे भक्षितो येन वातापे च महासुरः स
समुद्राशोषितो येन सोऽगस्त प्रियतां मम एवं तु दद्याद्यो सर्वं मगस्ते वैदिशं प्रति सर्वपापविनिर्मुक्तस्ततस्तमस्तितुस्तरम् एवं ते कथं सर्वं भरद्वाजा महामुने पुराणं नारसिंहं च मुनीनां सन्निधो मया सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चैव सर्वमेव प्रकीर्तितं ब्रह्मणैव पुरा प्रोक्तं मरिच्यादिषु वै मुने तेभ्यश्च भृगुणा प्रोक्तं मार्कण्डेयाय वै ततः मार्कण्डेयेन वै प्रोक्तं राज्ञो नागकुलस्य प्रसादान् नरसिंहस्य प्राप्तं व्यासेन धीमता तत्प्रसादान् मया प्राप्तं सर्वपापप्रणाशनं पुराणं नरसिंहस्य मया च कृतं तव मुनीनां सन्निधौ पुण्यं स्वस्ति तेस्तु व्रजाम्यहं य शृणोति स्थिरभूत्वा पुराणं ह्येतदुत्तमम् माघे मासे प्रयागे तो सस्नानफलमाप्नुयात् यो भक्त्या श्रावयेद्भक्ता नित्यं नरहरिरिदम् सर्वतीर्थफलं प्राप्य विष्णुलोके महीयते श्रुत्वैतं स्नातके सार्धं भरद्वाजो महामतिः सूत्रमभ्यर्च्य तत्रैव स्तुवान् मुनयो गताः सर्वपापहरं पुण्यं पुराणं नृसिंहात्मजम् पठतां शृण्वतां नृणां नरसिंहः प्रसीदते प्रसन्ने देवदेवेशे सर्वपापक्षयो भवेत् प्रच्छेण पापबन्धास्ते मुक्तिं यान्ते नरा इति श्रीनरसिंहपुराणे मानसतीर्थव्रतं नाम सप्तषष्टितमोऽध्यायः। अथ अष्टषष्टितमोऽध्यायः। नरसिंह पुराण के पठन और श्रवण का फल। सूत उवाच इत्येतत् सर्वमाख्यातं पुराणं नारसिंहकं सर्वपापहरं पुण्यं सर्वदुःखनिवारणं समस्तपुण्यफलदं सर्वयज्ञफलप्रदं ये पठन्त्यपि शृण्वन्ति श्लोकं श्लोकार्धमेव वा न तेषां पापबन्धस्थो कदाचिदपि जायते विष्णुवर्पितमिदं पुण्यं पुराणं सर्वकामदं भक्त्या च वदतामेतत् शृण्वतां च फलं शृणु शतजन्मार्जिते पापे सद्य एव विमोचिताः सहस्रकुलसंयुक्ता प्रयान्ति परमं पदं किं तीर्थे गोप्रदानिर्वा तपोभिर्वा किमध्वरे अहन्यहनि गोविन्दं तत्परत्वेन शृण्वताम् या पठेत् प्रातरुत्थाय यदस्य श्लोकविंशतिम् ज्योतिष्ठोम फलं प्राप्य विष्णुलोके महीयते एतत् पवित्रं पूज्यं च न वाच्यमकृतात्मनां द्विजानां विष्णुभक्तानां श्राव्यमेतन्न संशयः एतत् पुराणश्रवणं विहामुत्रा सुखप्रदं वदतां शृण्वतां सद्य सर्वपापप्रणाशनं मौनात्र किमुक्तेन भूयो भूयो मुनीश्वराः श्रद्धया वापे श्रोतव्यमिदमुत्तमं भरद्वाज मुखा सर्वे कृतकृत्या द्विजोत्तमाः सूतं मृष्टा प्रपूज्याथ सर्वे स्वस्वाश्रमं ययुः इति श्रीनरसिंहपुराणे सूतभरद्वाज संवादे सर्वदुःखोपहरं श्रीनरसिंहपुराणस्य माहात्म्यं समाप्तम्।